नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तद्नैर्गम्यं ब्रह्मैव संस्थितं मनोवाणिविहीनं नो मनोवाणिमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम्। त्वद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वित। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे चाभक्तानां विघ्नकारिणे। अमेय मायाया चैव संयुक्ताय नमो नमः। योगरूपाय वै तुभ्यं योगिभ्यो मोहदाय ते विनाकाय सर्वेश नमः श्रृन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये। एकदन्ताय देवाय मायिभ्यो मोहदाय ते नमो नमः परेशाय परात्परतमाय ते। निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे। अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्डये हर्ते कर्त्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शन सुधापानाद्धन्तं मे भ्रान्तिजं महत मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया। न भिन्नं परिपश्यामि त्वद्रुते गणनायक शान्तिदं योगमासाद्य प्रसादात् न संशयः। भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो कुरूपां गाणपत्यं त्वं प्रेमयुक्तं च ते पदी। इत्युक्ता वीररामाथ तं पुनर्गणपो वदत मदीया भक्तिरन्त्यन्तं भविष्यति सदा चला न योगाच्चलनं क्वापि भविष्यति महामुने। सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि। त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत्। पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्ता तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम्। इत्याख्यानं नारदीयं कथितं ते प्रजापते। शृणुयाद्य पठेद्वायः सोऽपि सद्गतिमाप्नुयात्। इति नारदमुनिना प्रोक्ता गणेशस्तुतिः समाप्ता। नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तद्नैर्गम्यं ब्रह्मैव संस्थितं। मनोवाणिविहीनं नो मनोवाणिमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम्। त्वद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वित। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे चाभक्तानां विघ्नकारिणे। अमेय मायाया चैव संयुक्ताय नमो नमः। योगरूपाय वै तुभ्यं योगिभ्यो मोहदाय ते। विनाकाय सर्वेश नमः श्रृन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये। एकदन्ताय देवाय मायिभ्यो मोहदाय ते नमो नमः। परेशाय परात्परतमाय ते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे। महाकुवाहनायैव मूषकध्वजधारिणे। अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्डये। हर्ते कर्त्रे सदा पात्रे नानाभेदमयाय च। त्वद्दर्शन सुधापानाद्धन्तं मे भ्रान्तिजं महत। मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया। न भिन्नं परिपश्यामि त्वद्रुते गणनायक। शान्तिदं योगमासाद्य प्रसादात् तेन संशयः। भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो। कुरूपां गाणपत्यं त्वं प्रेमयुक्तं च ते पदी। इत्युक्ता वीररामाथ तं पुनर्गणपो वदत। मदीया भक्तिरन्त्यन्तं भविष्यति सदाचला। न योगाच्चलनं क्वापि भविष्यति महामुने। सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि। त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत्। पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्ता तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम्। इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्वा यः सोऽपि सद्गतिमाप्नुयात् इति नारदमुनिना प्रोक्ता गणेशस्तुतिः समाप्ता। नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तज्ज्ञैर्गम्यं ब्रह्मैव संस्थितं मनोवाणिविहीनं नो मनोवाणिमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम्। त्वद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वित। नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे चाभक्तानां विघ्नकारिणे। अमेय मायाया चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनाकाय सर्वेश नमः शृन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये। एकदन्ताय देवाय मायिभ्यो मोहदायते नमो नमः परेशाय परात्परतमाय ते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे। अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्डये हर्ते कर्त्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शन सुधापानाद्धन्तं मे भ्रान्तिजं महत मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया। न भिन्नं परिपश्यामि त्वद्रुते गणनायक शान्तिदं योगमासाद्य प्रसादात् तेन संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो कुरूपां गाणपत्यं त्वं प्रेमयुक्तं च ते पदी। इत्युक्ता वीररामाथ तं पुनर्गणपो वदत मदीया भक्तिरन्त्यन्तं भविष्यति सदाचला न योगाच्चलनं क्वापि भविष्यति महामुने। सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि। त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत्। पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम्। इत्युक्ता तस्य हृदये ययौ लीनो गजाननः। सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम्। इत्याख्यानं नारदीयं कथितं ते प्रजापते। शृणुयाद्यः पठेद्वा यः सोऽपि सद्गतिमाप्नुयात्। इति नारदमुनिना प्रोक्ता गणेशस्तुतिः समाप्ता। नमामि गणनाथं तं सर्वविघ्नविनाशिनं। वेदान्तागोचरं तज्ज्ञैर्गम्यं ब्रह्मैव संस्थितं। मनोवाणिविहीनं नो मनोवाणिमयं न च। ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम्। त्वद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा। इत्युक्त्वा पूजयामास भक्तिभावसमन्वित। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे। अमेय मायाया चैव संयुक्ताय नमो नमः। योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते। विनाकाय सर्वेश नमः श्रृन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये। एकदन्ताय देवाय मायिभ्यो मोहदायते। नमो नमः परेशाय परात्परतमाय ते। निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे। महाकुवाहनायैव मूषकध्वजधारिणे। अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्डये। हर्ते कर्त्रे सदा पात्रे नानाभेदमयाय च। त्वद्दर्शन सुधापानाद्धन्तं मे भ्रान्तिजं महत। मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया। न भिन्नं परिपश्यामि त्वद्रुते गणनायक। शान्तिदं योगमासाद्य प्रसादात् तेन संशयः। भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो। कुरूपां गाणपत्यं त्वं प्रेमयुक्तं च ते पदी। इत्युक्ता वीररामाथ तं पुनर्गणपो वदत। मदीया भक्तिरन्त्यन्तं भविष्यति सदा चला। न योगाच्चलनं क्वापि भविष्यति महामुने। सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि। त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत्। पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम्। इत्युक्ता तस्य हृदये ययौ लीनो गजाननः। सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम्। इत्याख्यानं नारदीयं कथितं ते प्रजापते। शृणुयाद्य पठेद्वायः सोऽपि सद्गतिमाप्नुयात्। इति नारदमुनिना प्रोक्ता गणेशस्तुतिः समाप्ता। नमामि गणनाथं तं सर्वविघ्नविनाशिनं। वेदान्तागोचरं तद्नैर्गम्यं ब्रह्मैव संस्थितं। मनोवाणिविहीनं नो मनोवाणिमयं न च। ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम्। त्वद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा। इत्युक्त्वा पूजयामास भक्तिभावसमन्वित। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे। अमेय मायाया चैव संयुक्ताय नमो नमः। योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते। विनाकाय सर्वेश नमः श्रृन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये। एकदन्ताय देवाय मायिभ्यो मोहदायते। नमो नमः परेशाय परात्परतमाय ते। निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे। महाकुवाहनायैव मूषकध्वजधारिणे। अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्डये। हर्ते कर्त्रे सदा पात्रे नानाभेदमयाय च। त्वद्दर्शन सुधापानाद्धन्तं मे भ्रान्तिजं महत। मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया। न भिन्नं परिपश्यामि त्वदृते गणनायक। शान्तिदं योगमासाद्य। प्रसादात् न संशयः। भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो। कुरु पाङ्गाणपत्यं त्वं प्रेमयुक्तं च ते पदी। इत्युक्ता वीररामाथ तं पुनर्गणपो वदत। मदीया भक्तिरन्त्यन्तं भविष्यति सदा चला। न योगाच्चलनं क्वापि भविष्यति महामुने। सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि। त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत्। पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम्। इत्युक्ता तस्य हृदये ययो लीनो गजाननः। सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम्। इत्याख्यानं नारदीयं कथितं ते प्रजापते। शृणुयाद्यः पठेद्वा यः सोऽपि सद्गतिमाप्नुयात्। इति नारदमुनिना प्रोक्ता गणेशस्तुतिः समाप्ता। नमामि गणनाथं तं सर्वविघ्नविनाशिनं। वेदान्तागोचरं तद्नैर्गम्यं ब्रह्मैव संस्थितं। मनोवाणिविहीनं नो मनोवाणिमयं न च। ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम्। त्वद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा। इत्युक्त्वा पूजयामास भक्तिभावसमन्वित। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे। अमेय मायाया चैव संयुक्ताय नमो नमः। योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते। विनाकाय सर्वेश नमः श्रृन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये। एकदन्ताय देवाय मायिभ्यो मोहदायते। नमो नमः परेशाय परात्परतमाय ते। निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे। महाकुवाहनायैव मूषकध्वजधारिणे। अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्डये। हर्ते कर्त्रे सदा पात्रे नानाभेदमयाय च। त्वद्दर्शन सुधापानाद्धन्तं मे भ्रान्तिजं महत। मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया। न भिन्नं परिपश्यामि त्वद्रुते गणनायक शान्तिदं योगमासाद्य प्रसादात् न संशयः। भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो कुरूपां गणपत्यं त्वं प्रेमयुक्तं च ते पदी। इत्युक्ता वीररामाथ तं पुनर्गणपो वदत मदीया भक्तिरन्त्यन्तं भविष्यति सदा चला न योगाच्चलनं क्वापि भविष्यति महामुने। सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि। त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत्। पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम्। इत्युक्ता तस्य हृदये ययो लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम्। इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्यः पठेद्वायः सोऽपि सद्गतिमाप्नुयात्। इति नारदमुनिना प्रोक्ता गणेशस्तुतिः समाप्ता। नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तद्नैर्गम्यं ब्रह्मैव संस्थितं मनोवाणिविहीनं नो मनोवाणिमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम्। त्वद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वित। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे। अमेय मायाया चैव संयुक्ताय नमो नमः। योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनाकाय सर्वेश नमः श्रृन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये। एकदन्ताय देवाय मायिभ्यो मोहदायते नमो नमः परेशाय परात्परतमाय ते। निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे। अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्डये। हर्ते कर्त्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शन सुधापानाद्धन्तं मे भ्रान्तिजं महत। मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया। न भिन्नं परिपश्यामि त्वद्रुते गणनायक। शान्तिदं योगमासाद्य प्रसादात् न संशयः। भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो। कुरु पाङ्गाणपत्यं त्वं प्रेमयुक्तं च ते पदी। इत्युक्ता वीररामाथ तं पुनर्गणपो वदत। मदीया भक्तिरन्त्यन्तं भविष्यति सदा चला। न योगाच्चलनं क्वापि भविष्यति महामुने। सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि। त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत्। पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम्। इत्युक्ता तस्य हृदये ययो लीनो गजाननः। सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम्। इत्याख्यानं नारदीयं कथितं ते प्रजापते। शृणुयाद्य पठेद्वायः सोऽपि सद्गतिमाप्नुयात्। इति नारदमुनिना प्रोक्ता गणेशस्तुतिः समाप्ता। नमामि गणनाथं तं सर्वविघ्नविनाशिनं। वेदान्तागोचरं तद्नैर्गम्यं ब्रह्मैव संस्थितं। मनोवाणिविहीनं नो मनोवाणिमयं न च। ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम्। त्वद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा। इत्युक्त्वा पूजयामास भक्तिभावसमन्वित। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे। अमेय मायाया चैव संयुक्ताय नमो नमः। योगरूपाय वै तुभ्यं योगिभ्यो मोहदाय ते। विनाकाय सर्वेश नमः श्रृन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये। एकदन्ताय देवाय मायिभ्यो मोहदाय ते। नमो नमः परेशाय परात्पराय। परात्परतमाय ते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे। अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्डये हर्ते कर्त्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शन सुधापानाद्धन्तं मे भ्रान्तिजं महत मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया। न भिन्नं परिपश्यामि त्वद्रुते गणनायक शान्तिदं योगमासाद्य प्रसादात् न संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो कुरूपां गाणपत्यं त्वं प्रेमयुक्तं च ते पदी। इत्युक्ता वीररामाथ तं पुनर्गणपो वदत मदीया भक्तिरन्त्यन्तं भविष्यति सदा चला न योगाच्चलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि। त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्ता तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम्। इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्य पठेद्वायः सोऽपि सद्गतिमाप्नुयात् इति नारदमुनिना प्रोक्ता गणेशस्तुतिः समाप्ता। नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तद्नैर्गम्यं ब्रह्मैव संस्थितं मनोवाणिविहीनं नो मनोवाणिमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम्। त्वद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वित नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे। अमेय मायाया चैव संयुक्ताय नमो नमः योगरूपाय वै तुभ्यं योगिभ्यो मोहदाय ते विनाकाय सर्वेश नमः श्रृन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये। एकदन्ताय देवाय मायिभ्यो मोहदायते नमो नमः परेशाय परात्परतमाय ते। निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे। अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्डये हर्ते कर्त्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शन सुधापानाद्धन्तं मे भ्रान्तिजं महत मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया। न भिन्नं परिपश्यामि त्वद्रुते गणनायक शान्तिदं योगमासाद्य प्रसादात् न संशयः भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो कुरूपां गाणपत्यं त्वं प्रेमयुक्तं च ते पदी। इत्युक्ता वीररामाथ तं पुनर्गणपो वदत मदीया भक्तिरन्त्यन्तं भविष्यति सदा चला न योगाच्चलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि। त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम् इत्युक्ता तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम्। इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्य पठेद्वायः सोऽपि सद्गतिमाप्नुयात् इति नारदमुनिना प्रोक्ता गणेशस्तुतिः समाप्ता। नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तद्नैर्गम्यं ब्रह्मैव संस्थितं मनोवाणिविहीनं नो मनोवाणिमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम्। त्वद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वित नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे चाभक्तानां विघ्नकारिणे। अमेयमायाया चैव संयुक्ताय नमो नमः। योगरूपाय वै तुभ्यं योगिभ्यो मोहदायते विनाकाय सर्वेश नमः श्रृन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये। एकदन्ताय देवाय मायिभ्यो मोहदायते नमो नमः परेशाय परात्परतमाय ते। निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाकुवाहनायैव मूषकध्वजधारिणे। अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्डये हर्ते कर्त्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शन सुधापानाद्धन्तं मे भ्रान्तिजं महत मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया। न भिन्नं परिपश्यामि त्वद्रुते गणनायक शान्तिदं योगमासाद्य प्रसादात् न संशयः। भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो कुरूपां गणपत्यं त्वं प्रेमयुक्तं च ते पदी। इत्युक्ता वीररामाथ तं पुनर्गणपो वदत मदीया भक्तिरन्त्यन्तं भविष्यति सदा चला न योगाच्चलनं क्वापि भविष्यति महामुने। सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि। त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम्। इत्युक्ता तस्य हृदये ययौ लीनो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम्। इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्य पठेद्वायः सोऽपि सद्गतिमाप्नुयात्। इति नारदमुनिना प्रोक्ता गणेशस्तुतिः समाप्ता। नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तागोचरं तद्नैर्गम्यं ब्रह्मैव संस्थितं मनोवाणिविहीनं नो मनोवाणिमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम्। त्वद्दर्शनेन हेरम्ब कृतकृत्योऽहमञ्जसा इत्युक्त्वा पूजयामास भक्तिभावसमन्वित। नमो नमो गणेशाय विघ्नराजाय ते नमः। भक्तानां विघ्नहन्त्रे च भक्तानां विघ्नकारिणे। अमेय मायाया चैव संयुक्ताय नमो नमः। योगरूपाय वै तुभ्यं योगिभ्यो मोहदाय ते। विनाकाय सर्वेश नमः श्रृन्तामणे नमः। अनन्तमहिमाधार नमस्ते चन्द्रमौलये। एकदन्ताय देवाय मायिभ्यो मोहदाय ते। नमो नमः परेशाय परात्परतमाय ते। निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे। महाकुवाहनायैव मूषकध्वजधारिणे। अनादये नमस्तुभ्यं ज्येष्ठराजाय ढुण्डये। हर्ते कर्त्रे सदा पात्रे नानाभेदमयाय च। त्वद्दर्शन सुधापानाद्धन्तं मे भ्रान्तिजं महत। मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया। न भिन्नं परिपश्यामि त्वद्रुते गणनायक। शान्तिदं योगमासाद्य प्रसादात् तेन संशयः। भक्तिं देहि गणाधीश परां त्वत्पादपद्मयो। कुरूपां गाणपत्यं त्वं प्रेमयुक्तं च ते पदी। इत्युक्ता वीररामाथ तं पुनर्गणपो वदत। मदीया भक्तिरन्त्यन्तं भविष्यति सदा चला। न योगाच्चलनं क्वापि भविष्यति महामुने। सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि। त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत्। पठते शृण्वते चैव भुक्तिमुक्तिप्रदायकम्। इत्युक्ता तस्य हृदये ययौ लीनो गजाननः। सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम्। इत्याख्यानं नारदीयं कथितं ते प्रजापते। शृणुयाद्यः पठेद्वायः सोऽपि सद्गतिमाप्नुयात्। इति नारदमुनिना प्रोक्ता गणेशस्तुतिः समाप्ता। नमामि गणनाथं तं सर्वविघ्नविनाशिनं। वेदान्तागोचरं तद्नैर्गम्यं ब्रह्मैव संस्थितं। मनोवाणिविहीनं नो मनोवाणिमयं न च। ब्रह्मेशानमीशानं। ईशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम्। त्वद्दर्शनेन।